Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yogaha, Shlokas 45 and 46. Traigunya Vishaya Vedaha Nistraigunyo Bhavarjuna Nirdvandvo Nityasatvastaha Niryoga Kshema Atmavan Yavanartha Udapane सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः हरिः ओम्।